Namaste devotees. Lord Narayan has told a very powerful stotra of Mother Goddess Lakshmi to Devarshi Narad. Today, let's listen to a mantra from that stotra. This mantra, when chanted or heard with devotion, gives success, fulfills desires, gives wealth and also health. So, try to listen to this mantra on every Fridays. Before listening to this powerful Mother Goddess Lakshmi mantra, if you are new to the channel, subscribe the channel, press the nearby bell icon and select all option. Koti Sankhyam Prajaptopi Na Mantrah Siddhidayakah. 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 Koti Sankhyam Prajaptopi न मन्त्रः सिद्धिदायकः। कोटिसङ्ख्यं प्रजप्तोऽपि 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 न मन्त्रः सिद्धिदायकः।